श्रीगिरीशाय देवाय वन्दनाथाय मङ्गलम् सत्यानन्दस्वरूपाय नित्यानन्दविदायिने सत्याय श्रुतिगम्याय श्रीगिरीशाय मङ्गलम् कर्पूरमः मङ्गलनीराजनदीपं दर्शयामि नीरुञ्चंడి नीराजनानान्ते शुद्ध आचमनीयं समर्पयामि नमस्कारान् समर्पयामि नमस्करोमि जय बोल श्री कैलासेश्वर भगवान की हर नमः पार्वती पतये शिव हर हर महादेव शंभो शंकर ओम नमः शिवाय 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 सर మీరు అక్షరాలు పట్టుకోండి మూడు ప్రదక్షిణలు చేసుకోవాలి అక్కడే यानि गानि दमामानि जन्मान्तर्गतानि जाय तानि तानि प्रदक्षिणं देव